ओम श्री महागणाधिपतये नमः, श्री महासरस्वत्यै नमः, श्री गुरुभ्यो नमः, हरिः ओम। अथ गायत्री कवचम्। ओम अस्य श्री गायत्री कवचस्य ब्रह्मा ऋषिः गायत्री छन्दः गायत्री देवता भूः बीजं भुवः शक्तिः शिवः कीलकम् गायत्री प्रीत्यर्थं जपे विनियोगः ध्यानम्। ओम पंचवक्त्रां दशभुजां सूर्यकोटिसमप्रभां सावित्रीं ब्रह्मवरदां चंद्रकोटिसुशीतलां त्रिनेत्रां सितवक्त्रां च मुक्ताहारविराजितां वराभयां कुशकसा हेमपात्राक्षमालिकां शंखचक्राब्जयुगलं कराभ्यां तदतीं वरां सितपंकजसंस्था च हंसारूढां सुखस्मितां ध्यात्वैवं मानसां भोजे गायत्री कवचं जपेत। ओम ब्रह्मोवाच विश्वामित्र महाप्राज्ञा गायत्री कवचं शृणु यस्य विज्ञानमात्रेण त्रैलोक्यं वसयेत् क्षणात् सावित्री मे शिरः पातु शिखायां अमृतेश्वरी ललाटं ब्रह्मदैवत्या भ्रुवौ मे पातु वैष्णवी कर्णौ मे पातु रुद्राणी सूर्या सावित्रिकाम्बिका गायत्री वदनं पातु शारदा दशनच्छदौ द्विजान् यज्ञप्रिया पातु रसनायां सरस्वती सांख्यायने नासिकां मे कपोलौ चंद्रहासिनी चिबुकं वेदगर्भा च कंठं पात्वघनासिनी स्तनौ मे पातु इन्द्राणी हृदयं ब्रह्मवादिनी उदरं विश्वभोक्त्री च नाभौ पातु सुरप्रिया जघनं नारसिंही च पृष्ठं ब्रह्मांडधारिणी पार्श्वौ मे पातु पद्माक्षी गुह्यं गोगोप्त्रिकावतु ऊर्वोरोंकाररूपा च जान्वोः सन्ध्यात्मिकावतु जंघयोः पातु अक्षोभ्या गुल्भयोर्ब्रह्मशीर्षका सूर्या पदद्वयं पातु चंद्रा पादांगुलिषु च सर्वांगं वेदजननी पातु मे सर्वदा नघा इत्येतत् कवचं ब्रह्मन् गायत्र्याः सर्वपावनं पुण्यं पवित्रं पापघ्नं सर्वरोगनिवारणं त्रिसंध्यं यः पठेद् विद्वान् सर्वान् कामान् नवाप्नुयात् सर्वशास्त्रार्थतत्त्वज्ञः स भवेद् वेदवित्तमः सर्वयज्ञफलं प्राप्य ब्रह्मान्ते समवाप्नुयात् प्राप्नोति जपमात्रेण पुरुषार्थांश्चतुर्विधान् इति श्री विश्वामित्र संहितोक्तं गायत्रीकवचं सम्पूर्णं। सर्वे जनाः सुखिनो भवन्तु, लोकाः समस्ताः सुखिनो भवन्तु। ओम नमः शिवाय।